ವೀಕ್ಷಕರಿಗೆ ನಮಸ್ಕಾರ ಈ ಅಷ್ಟೋತ್ತರವನ್ನು ಶ್ರೀ ಗೌರಿ ಅಷ್ಟೋತ್ತರವನ್ನು ಅನ್ಯೋನ್ಯ ದಾಂಪತ್ಯಕ್ಕಾಗಿ ಹಾಗೆ ದೀರ್ಘ ಸೌಮಂಗಲ್ಯಕ್ಕಾಗಿ ಪ್ರಾರ್ಥಿಸಿ ಅಷ್ಟೋತ್ತರವನ್ನು ಹೇಳುತ್ತಾರೆ ವೀಕ್ಷಕರೇ ಈಗ ಅಷ್ಟೋತ್ತರವನ್ನು ಶುರು ಮಾಡೋಣ ಓಂ ಶಿವಾಯ ನಮಃ ಓಂ ಶ್ರೀ ಮಹಾವಿದ್ಯಾಯ ನಮಃ ॐ श्रीमन्मकुटमण्डिताय नमः ॐ कल्याणे नमः ॐ करुणारससागराय नमः ॐ कमलाराध्याये नमः ॐ कलिप्रभृतिसंसेव्याये नमः ॐ कमलासनसंस्तुताये नमः ॐ अम्बिकाये नमः ॐ अनेकसौभाग्यधात्रे नमः ॐ आनन्दविग्रहाय नमः ईशानत्रयनिर्मुक्ताये नमः ॐ मृत्सरोरुवासिन्ये नमः ॐ आद्यन्तरहिताय नमः ॐ अनेककोटिभास्करवल्लभाय नमः ॐ ईश्वरोत्सङ्गनिलयाये नमः ॐ नीतिपादविनाशिन्ये नमः ॐ इन्दिरारतिसंसेव्याय नमः ॐ ईश्वरार्धशरीरिण्ये नमः ॐ लक्षार्थरूपायै नमः ॐ लक्ष्मीशब्रह्मेशामरपूजिताये नमः ॐ उत्पत्त्यादिविनिर्मुक्तायै नमः ॐ विद्याप्रतिपादिन्ये नमः ॐ ऊर्ध्वलोकप्रधात्रे नमः ॐ आनिरुद्धिविवर्जितायै नमः ॐ सर्वेश्वर्ये नमः ॐ सर्वलभ्याये नमः ॐ गुरुमूर्तिस्वरूपिण्ये नमः ॐ समस्तप्राणिनिलयाय ये नमः ॐ सर्वलोकसुन्दर्ये नमः ॐ कामाक्षे नमः ॐ कामदात्रे नमः ॐ कामेशाङ्कनिवासिन्ये नमः ॐ हरार्ददेहाये नमः ॐ कल्हारभूषिताये नमः ॐ हरिलोचनाये नमः ॐ ललिताये नमः ॐ लाकिनीसेव्याय नमः ॐ लब्धैश्वर्यप्रवर्तिन्ये नमः ओम रिंकार पद्मनिलया नमः ओम रिंकारार्ण वकौस्तुभा नमः ओम समस्तलोक नमः ओम सर्वभूतेश्वरये नमः ओम करिंद्र रूढ़ नमः ओम कमलेश सहोदर नमः ॐ लक्षागाघोषाम्भायै नमः ॐकारबिन्दुलक्षिताये नमः ॐ एकाक्षर्ये नमः ॐ एकरूपायै नमः ॐ ऐश्वर्यफलदायिन्ये नमः ॐकारवर्णनिलयाय ये नमः ॐ औदार्यादिप्रदाये नमः ओम गायत्री नमः ओम गिरिजा कन्याये नमः ओम गूढार्थ बोधिन्ने नमः ओम चंद्रशेखरार्दंगये नमः ओम चूड़ा मणि विभूषिताये नमः ओम जाजी चंपकपुन्नगा केतकी कुसुमार्चिताये नमः ॐ तनुमध्याये नमः ॐ दानवेन्द्रसंवृत्यै नमः ॐ दीनरक्षिण्यै नमः ॐ स्वधर्मपरसंसेव्यायै नमः ॐ धनधान्याभिरुद्धिदायै नमः ॐ नारायणे नमः ॐ नामरूपविवर्जितायै नमः ॐ अपराजिताय नमः ॐ परमानन्दरूपाय नमः ॐ परमानन्दाये नमः ॐ पाशाङ्कुशभयावरबिलःसत्करपल्लवाय नमः ॐ पुराणपुरुषसेव्याय नमः ॐ पुष्पमालाविराजिताय नमः ॐ फणीन्द्ररत्नशोभाढ्याय नमः ॐ भदरीवनवासिन्ये नमः ॐ बालाये नमः ॐ विक्रमसंरुष्टाये नमः ॐ बिम्बोष्ट्ये नमः ॐ बिल्वपूजिताये नमः ॐ बिन्दुचक्रैकनिलयाये नमः ॐ भवारण्यधवानलाये नमः ॐ भवान्ये नमः ॐ भवरोगये नमः ॐ भवदेहार्दधारिण्ये नमः ॐ भक्तसेव्याये नमः ॐ भक्तिगण्याये नमः ॐ भाग्यावृद्धिप्रदायिन्ये नमः ॐ भूतिदात्रे नमः ओम भैरवादि संवृताय नमः ओम श्री महेश्वर्य नमः ओम सर्वेष्ठाय नमः ओम श्री महादेव नमः ओम त्रिपुर सौंदर्य नमः ओम मुक्तिदात्रे नमः ओम राजराजेश्वर्य नमः प्रदायिन्ये नमः नम ओं भावूपा नमः ओम विश्वि नमः ओम शे नमः ओम क्षत्रसंह नमः ओं त्रिपुरा नमः नम ओं त्रिपुरेशर्े नमः ओं श्री शारदा संसेव्याये नमः ॐ श्री मत्सिम्हासनेश्वर नमः ओम श्री मनमुनिन्द्रसेविया ये नमः ओम श्री मन श्री मन्नमरणायिका ये नमः ओम महाजयर ये नमः ओम महोसाहा ये नमः ओम श्री राजराजेश्वर नमः ॐ श्रीस्वर्णगौर्ये नमः इति श्रीगौरी अष्टोत्तरशतनामावळि सम्पूर्णम्